नमस्कार, हम ज्योति मिश्रा मिथिला गीतमाला चैनल में अहाँ सबके स्वागत करै छी। एखन हम एक दुर्गा क्षमा प्रार्थना गाबि रहल छी, सुनबै, लाइक सब्सक्राइब कऽ देब। अपराध सहस्राणि क्रियन्ते हर्निसंमया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि न जानामि विसर्जनम् पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराध शतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं संवाप्नोति न तां ब्रह्मादयः सुराः। सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद्विस्मृतेर्भ्रान्त्या यन्नूनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्मातः सच्चिदानन्द विग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी। गुह्याति गुह्य गोप्त्रीं त्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। श्री दुर्गार्पणमस्तु।